इति ते ज्ञानमाख्यातम् गुह्याद्गुह्यतरम् मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु इति ते ज्ञानम् आख्यातुम् गुह्याद् गुह्यतरम् मया അശേഷേണ യഥാ ത तम् गुह्याद् गुह्यतरम् मया गुह्याद्गुह्यतरम् मया विमृश्यैतदशेषेण विमृश्यैतदशेषेण यथेच्छसि तथा कुरु यथेच्छसि तथा कुरु इति ज्ञानमाख्यातं गुह्यात् गुह्यतरम् मया इति ते ज्ञानमाख्यातम् गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु विमृश्यैतदशेषेण यथेच्छसि तथा कुरु इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु